Mysore V Amba Prasad Music Presents Shri Gurubhyo Namaha Harihi Om Nahi Prapashyami Nahi Prapashyami Nahi Prapashyami Mamapanudyat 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 Yachokam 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 Uchoshanam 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 Indriyanam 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 Avapya Bhumau Avapya Bhumau Avapya Bhumau Asapatnam Ruddham Asapatnam Ruddham Asapatnam Ruddham Rajyam Suranamapi Rajyam Suranamapi Rajyam Suranamapi Chadhipatyam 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 Nahi Prapashyami Mamapanudyat Nahi Prapashyami Mamapanudyat Nahi Prapashyami Mamapanudyat Yachokamuchoshanam Indriyanam Yachokamuchoshanam Indriyanam Yachokamuchoshanam Indriyanam Avapya Bhumavasapatnam Ruddham Avapya Bhumavasapatnam Ruddham Avapya Bhumavasapatnam Ruddham Rajyam Suranamapi Chadhipatyam Rajyam Suranamapi Chadhipatyam Rajyam Suranamapi Chadhipatyam Nahi Prapashyami Mamapanudyat Yachokamuchoshanam Indriyanam Nahi Prapashyami Mamapanudyat Yachokamuchoshanam Indriyanam Nahi Prapashyami Mamapanudyat Yachokamuchoshanam Indriyanam Avapya Bhumavasapatnam Ruddham Rajyam Suranamapi Chadhipatyam Avapya Bhumavasapatnam Ruddham Rajyam Suranamapi Chadhipatyam Avapya Bhumavasapatnam Ruddham Rajyam Suranamapi Chadhipatyam Nahi Prapashyami Mamapanudyat Yachokamuchoshanam Indriyanam Avapya Bhumavasapatnam Ruddham Rajyam Suranamapi Chadhipatyam Nahi Prapashyami Mamapanudyat Yachokamuchoshanam Indriyanam अवाप्य भूमावसपत्नम ऋद्धम राज्यम सुराणामपि चाधिपत्यम् नहि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणम् इन्द्रियाणाम् अवाप्य भूमावसपत्नम ऋद्धम राज्यम सुराणामपि चाधिपत्यम् संजय उवाच संजय उवाच संजय उवाच एवमुक्त्वा हृषीकेशम् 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 गुडाकेशः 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 परन्तप परन्तप
परन्तप नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीम् बभूवः एवमुक्त्वा हृषीकेशम् गुडाकेशः परन्तप नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप नयोत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप नयोत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप नयोत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोः उभयोर्मध्ये विषीदन्तम् इदं वचः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः
सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच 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 अशोच्यान् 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 अन्वशोचस्त्वम् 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 प्रज्ञावादांश्च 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 भाषसे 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 गतासून् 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 अगतासूंश्च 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 नानुशोचन्ति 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 पण्डिताः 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 अशोच्यानन्वशोचस्त्वम् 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 प्रज्ञावादांश्च भाषसे प्रज्ञावादांश्च भाषसे प्रज्ञावादांश्च भाषसे गतासूनगतासूंश्च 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 नानुशोचन्ति पण्डिताः नानुशोचन्ति पण्डिताः नानुशोचन्ति पण्डिताः अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः नत्वेवाहम् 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 जातुनासम् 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 नत्वं नेमे नत्वं नेमे
नत्वं नेमे जनाधिपाः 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 नचैव न भविष्यामः न भविष्यामः न भविष्यामः सर्वे वयमतः परम् नत्वेवाहं जातु नासम् नत्वेवाहं जातु नासम् नत्वं नेमे जनाधिपाः नत्वं नेमे जनाधिपाः नत्वं नेमे जनाधिपाः नचैव न भविष्यामः सर्वे वयमतः परम् नत्वेवाहं जातु नासं नत्वं नेमे जनाधिपाः नचैव न भविष्यामः सर्वे वयमतः परम् नत्वेवाहं जातु नासं नत्वं नेमे जनाधिपाः देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र नमुह्यति देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र नमुह्यति
देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र नमुह्यति तथा देहान्तरप्राप्तिर्धीरस्तत्र नमुह्यति तथा देहान्तरप्राप्तिर्धीरस्तत्र नमुह्यति देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र नमुह्यति देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र नमुह्यति देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र नमुह्यति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनः अनित्याः तांस्तितिक्षस्व भारत मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तांस्तितिक्षस्व भारत मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तांस्तितिक्षस्व भारत आगमापायिनो नित्यास्तांस्तितिक्षस्व भारत आगमापायिनो नित्यास्तांस्तितिक्षस्व भारत मात्रा
watch more videos from our YouTube channel, please click on the links given in the description box below.